संस्कृतं प्रति स्वागतम् इयमत्र दुर्गा आदौ प्रमुखवार्ताः ന്യൂസ് ഹെഡ്ലൈൻസ് brought you by RG നല്ലെണ്ണ. ആർജിക്കാം നല്ലൊരു പ്രാർത്ഥനാശീലം. രമേശ് RG നല്ലെണ്ണ. जयपुरे निबद्धस्य शानवासस्य प्रश्नकरणाय केरळस्य इंटेलिजेन्स् उद्योगस्थः शानवासस्य पद्धतिः राष्ट्रस्य विभिन्नेषु स्थानेषु स्फोटनं कर्तुं वरिष्ठराजनैतिकनेतॄन् हन्तुं च आचारसंस्थायाः ISI इत्यस्य अस्य वर्षस्य भौतिकशास्त्र नोबेल् बहुमतिः त्रिभ्यः अलन आस्पेक्ट, जॉन F. क्लोसर, आंटन सिलिंगर इत्येतेभ्यः अस्ति. नोबेल् क्वांटम मेकानिकल इत्यत्र कृतेभ्यः योग्यदानेन अस्ति. इति बहुमतिः रसन्द्रस्य बहुमतया श्वः ज्ञापयिष्यति. CPM दलस्य लौकिकसचिवः सीताराम येचूरिनः गृहे देहल्याः माध्यमप्रवर्तकानां गृहेषु च आरक्षकानाम् अनुसन्धानं न्यूस् क्लिक् नाम्नि न्यूस् पोर्टल् सम्बन्धीनां माध्यमप्रवर्तकानां गृहेषु एव अनुसन्धानं प्रवृत्तम्. देहली विशेष आरक्षक एककं जयपुरात् निबद्धनम् IS आतङ्कवादिनां शानवासं देशीयान्वेषणसंस्था निरुद्धं प्रश्नकरणं करिष्यति. एषः कैरळीय नेतारः प्रभृतीन् हन्तुं च पद्धतिं रूपीकृतवान् इति देशीयान्वेषणसंस्थायै सूचना प्राप्ता. देशस्य विभिन्नस्थानेषु स्फोटनं कर्तुं पद्धतिरूपीकरणमध्ये एव शानवास् आरक्षकबद्धः जातः. राजस्थानस्थ जयपुरात् गतदिने आसीत् IS आतङ्कवादी शानवास् इति शाफी उसामा देहली विशेष आरक्षक एककेन निबद्धः जातः. प्राथमिकप्रश्नकरणे त्रासाजनकवृत्तान्तः आरक्षकैः प्राप्ताः. राष्ट्रे स्फोटनपरम्परा निर्माणम् आसीत् शानवासस्य लक्ष्यं. विशेषतः दक्षिणभारते केरळप्रभृति राज्यान् लक्ष्यीकृत्य आसीत् शानवासस्य प्रक्रमः. एतदतिरिच्य केरळे केचन राजनैतिकसामूहिकनेतृं हन्तुं पद्धतयः सज्जीकृताः. बहुवारं केरळे आगतः शानवास् पश्चिमघट्टस्य वनप्रदेशेषु निवस्य रूपरेखा सज्जीकृता. एवमेव केरळयुक्तराज्येषु IS स्लीपर् एककानां रूपीकरणमध्ये आसीत् शानवास् निबद्धः जातः इति आरक्षकैः सूचना दत्ता. पूनेयाः IS मोड्यूल् अभ्योगे गत सेप्टेम्बर् मासे महाराष्ट्र आरक्षकाः शानवासम् अबध्नोत् चेदपि अयं बध्नात् पलायितवान्. ततः देशीयान्वेषणसंस्था महाराष्ट्र आरक्षकगणः देहली आरक्षकगणः च एनम् अन्विष्टवन्तः. शानवासस्य द्वौ सहचरौ जयपुरे देहली विशेष आरक्षक एककेन निबद्धौ. तदानीं तयोः हस्तेभ्यः आयुधानि भूषणैः रासद्रावकानि च आरक्षकैः स्वीकृतानि. वार्तादलं जनम्. कानाडायै अन्तिमप्रत्यादेशं दत्त्वा भारतं सप्ताहाभ्यन्तरे कानाडायाः 40 नयतन्त्र उद्योगस्थाः राष्ट्रं त्यजेयुः इति विदेशकार्यमन्त्रालयम्. उद्योगस्थानां संख्या न्यूनीकरात् इति कानाडां प्रति भारतेन उक्तम्. CPM दलस्य लौकिकसचिव सीताराम येचूरिनः गृहे देहल्याः माध्यमप्रवर्तकानां गृहेषु च आरक्षकम् अनुसन्धानं न्यूस् क्लिक् नाम्नि न्यूस् पोर्टल् सम्बन्धीनां माध्यमप्रवर्तकानां गृहेषु एव अनुसन्धानं प्रवृत्तम्. एषु एकः माध्यमप्रवर्तकः सीताराम येचूरिनः गृहे निवसति स्म. न्यूस् क्लिक् इत्यस्मै चैनात् भारतं विरुद्ध्य प्रवर्तनाय अवष्टम्बं प्राप्तमिति पूर्वमेव ज्ञापितम्. चीनादेशस्य अनुकूलिते भारतं विरुद्ध्य च वार्ताः निर्मातुम् अमेरिकन् कोटिपति मुखेन चैना न्यूस् क्लिक् इत्यस्मै धनं दत्तम् इति दृष्टम्. विषयेऽस्मिन् करदानक्षेत्रम् अभियोगं पञ्जीकृत्य अनुसन्धानं कुर्वदस्ति. समयेऽस्मिन् देहली विशेष आरक्षक एककेन न्यूस् क्लिक् सम्बन्ध माध्यमप्रवर्तकानां गृहेषु परिशोधना कृता. केषाञ्चन अङ्गसङ्गणकयन्त्राणि चलदूरवाण्यः च अगृह्णन् इति सूचना. केषाञ्चन माध्यमप्रवर्तकानां प्रश्नकरणं प्रचलति. एषु एकः
मृतः माध्यमप्रवर्तकः सीताराम येचूरिनः गृहे निवसति स्म। CPM दलस्य केन्द्रसभाकार्यालये कर्तुः पुत्रः अस्ति अयं माध्यमप्रवर्तकः। अतः एव CPM लोकसचिवस्य गृहे देहली आरक्षकेन अनुसन्धानं कृतम्। माध्यमप्रवर्तकेभ्यः स्वीकृतेषु चलदूरवाणीषु अङ्गसङ्गणकयन्त्रेषु च देहली आरक्षकाः शास्त्रीयानुसन्धानं करिष्यन्ति। समयेऽस्मिन् केचन माध्यमप्रवर्तकाः निबद्धः इति वृत्तान्तः सत्यविरुद्धः केवलम् अनुसन्धानं प्रवृत्तमिति देहली आरक्षकाः प्रास्तुत। वार्तादलं जनम्। अस्य वर्षस्य भौतिकशास्त्र नोबेल् बहुमतिः त्रिभ्यः अलन आस्पेक्ट्, जोनेफ्, क्लोसर्, आण्टन् सिल्मगर् इत्येतेभ्यः अस्ति। नोबेल् क्वाण्टम् मेकानिकल् इत्येतेभ्यः कृतेभ्यः योगदानेभ्यः अस्ति इयं बहुमतिः। क्वाण्टम् मेकानिकल् इत्यस्य आधारशिलानां विषये कृतेभ्यः सुप्रधानपरीक्षणेभ्यः नेतृत्वं दत्तम् इत्यतः अस्ति बहुमतिः। क्वाण्टम् इन्फर्मेशन् सैन्स् इत्यादि नूतनशास्त्रविभागेभ्यः एतेषां परीक्षणानि सहायकानि अभवन्। गतवर्षेऽपि भौतिकविज्ञानस्य नोबेल् बहुमतिः त्रिभ्यः आसीत्। परश्वः रसायनस्य बहुमतयः ख्यापयिष्यन्ति। लक्षद्वीपस्य संसत्सभा मोहम्मद फैसलाय प्रतिक्रिया। वधश्रमाभियोगे सः दूषकः इति निर्णयस्य स्थगनम् उच्चन्यायालये न कृतम्। अनेन पुनरपि योग्यता प्राप्ताय मोहम्मद फैसलाय संसत्सभाङ्गं पदं नष्टं भवति। किन्तु मोहम्मद फैसल युक्तप्रमादं ततः चतुर्थमपर्यन्तं दूषकानां दण्डकरणम् उच्चन्यायालयेन पुनरपि स्थगितम्। वधश्रमाभियोगे दूषितः इति नीचन्यायालयेन उक्तः निर्णयः उच्चन्यायालयेन अपि यदा न स्थगितः तदैव पुनरपि अयोग्यता प्राप्ताय मुहम्मद फैसलाय संसत्सभाङ्गपदं नष्टं भवति। सर्वोच्चन्यायालयस्य निर्देशानुसारम् अभियोगः द्विवारं परिगणय्य एव नगरी समित्याः निर्णयः। किन्तु प्रथमतः चतुर्थपर्यन्तं दूषकानां दण्डकरणं न्यायालयेन शिथिलीकृतम्। लक्षद्वीप शासन सभायै अडीशनल सोलिसिटर जनरल ARL सुन्दरेशन, DSD S मनु इत्यादयः प्रस्थिताः आसन्। पूर्वम् उच्चन्यायालयस्य अन्यया समित्या अन्यदूषकाणां दण्डनं विना मुहम्मद फैसलं विरुद्ध्य स्वीकृतं निर्णयं स्थगितमासीत्। फैसलः दूषकः इति निर्णयस्य संशोधनं न भवति चेत् पुनरपि निर्वाचनं भविष्यति। अनेन अधिक आर्थिक समस्या अपि भविष्यति इति दर्शयित्वा आसीत् समित्याः निर्णयः। किन्तु लक्षद्वीप शासनसभया दत्ते पुनर्निवेदने उच्चन्यायालयस्य त्रुटिः सञ्जाता इति दर्शयित्वा निर्णयोऽयं सर्वोच्चन्यायालयेन स्थगयित्वा पुनरपि निवेदनं द्रष्टुं निरदर्शयत्। मुहम्मद फैसल युक्त चतुर्भ्यः दूषकेभ्यः अभियोगे कवरत्ती सेशन्स् न्यायालयेन 10 वर्षाणां कारागारवासं 1 लक्षरूप्यकाणां दण्ड्यधनं च निर्दिष्टम्। नवोत्तर 2000तमे वर्षे कांग्रेस दलस्य मुहम्मद सालिहं निहन्तुं परिश्रमः कृतः इति अभियोगे आसीत् दण्डनम्। वार्तादलं जनम्। IG लक्ष्मणाय उच्चन्यायालयः 10,000 रूप्यकाणि अदण्डयत्। मुख्यमन्त्रिणः कार्यालयं विरुद्ध्य पञ्जीकृतं गभीर आक्षेपं युक्तम् अभियोगं निराकर्तुमपि न्यायालयेन अनुमतिः दत्ता। तस्य अनुमतिं विना विधिज्ञः एव आक्षेपान् योजितवान् इत्यासीत् लक्ष्मणस्य आक्षेपः। दण्डस्य मूल्यम् 1 मासाभ्यन्तरे प्राप्तव्यम् इति न्यायालयः निरदिशेत्। माता अमृतानन्दमयी देव्याः 70 जन्मदिनोत्सवे आनन्दपुरी मात्रे मलयाळभाषायां जन्मदिनस्य शुभाशयन् उक्त्वा प्रधानमन्त्री नरेन्द्रमोदी माता अमृतानन्दमयी देवी भारतस्य अभिमानं वर्तते इति प्रधानमन्त्री नरेन्द्रमोदी आभासीय माध्यमेन अभवत्। विश्वस्य विभिन्नेभ्यः भागेभ्यः आगता माता अमृतानन्दमयी देव्यायाः भक्तेभ्यः सायुज्यक्षणं प्रदातुं माता मञ्चे आगतवती। मातुः जन्मसन्देशं श्रुत्वा भक्तलक्षाणि। प्रधानमन्त्री नरेन्द्रमोदी माता अमृतानन्दमयी देव्यायै जन्मदिनस्य शुभकामनान् वीडियो सन्देशद्वारा प्रदात।
प्रधानमन्त्रिणा उक्तं यत् माता स्नेहस्य दयायाः सेवायाः च प्रतीकम् अस्ति इति। सेवा और आध्यात्मिकता की प्रतीक अम्मा माता अमृतानंदमयी जी को मेरा सादर प्रणाम। स्नेह तिंडे, कारुण्य तिंडे, सेवन तिंडे, त्याग तिंडे, पर्याय माण अम्मा माता अमृतानंदमयी देवी भारत तिंडे महत्ताय आध्यात्मिक पारंपर्य तिंडे नैरव काशीयण। 93 राष्ट्राणां प्रतिनिधयः, विभिन्नराज्याणां राज्यपालाः, केन्द्रमन्त्रिणः, सांस्कृतिक-राजनैतिकक्षेत्राणां प्रमुखाः, परिव्राजकश्रेष्ठाः च भागभूतं सांस्कृतिकमेलनम् उत्सवमञ्चे इदानीमपि प्रचलति। वार्तादलं जनम्। वार्ता संस्कृतम् अत्र सम्बध्यते। अग्रिमवार्ता संस्कृतं श्वः सायं 5:15 अधिकवार्तानां दृश्यानां कृते जनntv.com सन्दर्श्यतां। शुभं भूयात्।